జై శ్రీరామ్ అండి ఇప్పుడు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ యోగంలోని పంతొమ్మిదవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండు సార్లు చెప్తానండి మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి దీపో దీపో निवातस्थः नेङ्गते नेङ्गते सोपमा सोपमा स्मृता स्मृता योगिनो योगिनो यतचित्तस्य यतचित्तस्य युञ्जतो युञ्जतो योगमात्मनः योगमात्मनः इपदु मल्ली यथा दीपो यथा दीपो निवातस्थः निवातस्थः नेंगते नेंगते सोपमास्मृता सोपमास्मृता योगिनो योगिनो यतचित्तस्य यतचित्तस्य युञ्जतो युञ्जतो योगमात्मनः योगमात्मनः ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి నేంగతే मे गते सोपमास्मृता योगिनो यतचित्तस्य योगिनो यतचित्तस्य युञ्जतो योगमात्मनः युञ्जतो योगमात्मनः इप् मलि यथा दीपो निवातस् थः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य योगिनो यतचित्तस्य युञ्जतो योगमात्मनः యుంజతో తో ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసారి చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి యథా దీపో నివాతస్థః నేంగతే సోపమాస్తృత యోగినోయత చిత్తస్య यथा दीपो निवातस्थः नेङ्गते सोपमासृता योगिनो यतचित्तस्य दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमासृता योगिनो यतचित्तस्य दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्वृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य यथा दीपो निवातस्थः ने गते सोपमास्मृता योगिनो यतचित्तस्य दीपोनिवातस्थः नेङ्गते सोपमास्वृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्वृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः नेङ्गते सोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यथा दीपो निवातस्थः నేంగతే సోపమా స్మృత యోగినోయత చిత్తస్య యుంజతో యోగమాత్మన ఇప్పటివరకు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ సంయమ యోగంలోని పంతొమ్మిదవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి ఇరవైవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ హరే రామ राम राम हरे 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 कृष्ण हरे कृष्ण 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 हरे